ଆଜ୍ଞା, ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। कस्तूरी तिलकं ललाटपटले, वक्षस्थले कौस्तुभं, नासाग्रे वरमौक्तिकं, करतले वेणुं, करे कङ्कणम्। अधश्च ऊर्ध्वं प्रसृता तस्य शाखा गुणाः प्रवृद्धा विषयप्रवालाः। अधश्च मूलानि नुशन्त तानि कर्मानुबन्धेन मनुष्यलोके। नरोपमस्पृह तथोपलभ्यते नन्तो न चादीन च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलं मसङ्गशस्त्रेण दृढेन छित्त्वा तथा पदं तत्परिमार्गितव्यं। यथा प्रवृत्ति प्रसृता पुराणे निर्मानमोहाजितसङ्गदोष। गृहेत्वैतानि सञ्जातिर्वायुगन्धानि वासयात् स्तोत्रं चक्षुस्पर्शनं यामि हमो। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। सोमवत्पारसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहप्तवय ईश्वरः। यस्मात्क्षरमतीतोः मक्षरादपि चोत्तमः। अतस्मे लोकवेदै च प्रथिता पुरुषोत्तमं। यो मामेवमसम्मूढो जानाति पुरुषोत्तम स सर्वाभि भजति शास्त्रमिदमुक्तो मया नघ। एतद्बुद्ध्या बुद्धिमान् स्यात्। स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः। शान्तिर्विश्वे देवाः, शान्ति ब्रह्म, शान्तिः सर्वज्ञो शान्तिः, शान्तिरेव शान्तिः, सामा शान्तिरेधि। ॐ हरिः ॐ।